ओम मुनित्रयं नमस्कृत्य भक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्वहतीयप्रकरणम् अथवा ठगधिकारप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य षष्ठः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः, तत्प्रत्यनुपूर्वमीपलोमकूलम् इति। तत्र द्वितीयान्तात् प्रति अनु इति पूर्वकात् ईपलोमकूल इति क्रमशः तत्तत्प्रातिपदिकात् अर्थात् ईपान्तात् लोमान्तात् कूलान्तात् च प्रातिपदिकात् वर्तते इत्यस्मिन् अर्थे औत्सर्गिकः ठक् प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। तत्र क्रमशः अस्माभिः रूपाणि अपि साधितानि। तत्र नाम प्रतीपं वर्तते प्रातीपिकः इत्येकम् उदाहरणं, ततः आन्वीपिकः इति अपरम् उदाहरणं, तदनन्तरं प्रातिलोमिकः, आनुलोमिकः, प्रातिकूलिकः, आनुकूलिकः इत्यादीनि अन्यानि अपि उदाहरणानि तत्र अस्माभिः साधितानि। ततश्च अग्रिमं सूत्रं तत्र परिमुखञ्च इति अस्माभिः पठितं। तस्य अर्थः दृष्टः यत् परिमुख इति शब्दात् द्वितीयान्तात् वर्तते इत्यस्मिन् अर्थे तत्र ठक् इति प्रत्ययः भवति, परिमुखं वर्तते इत्यस्मिन् अर्थे। अतः परिमुखं वर्तते पारिमुखिकः इति उदाहरणं तत्र साधितं। ततः परं प्रयच्छति गर्ह्यम् इति उदाहरणम् अस्माभिः इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र गर्ह्यं प्रयच्छति इत्यस्मिन् अर्थे तत्र द्वितीयान्तात् प्रातिपदिकात् एवं खलु ठक् इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। द्विगुणार्थं द्रव्यं द्विगुणं भवति, तद्द्विगुणं प्रयच्छति यः सः द्वैगुणिकः भवति, एवं त्रिगुणं प्रयच्छति त्रैगुणिकः भवति इति रूपद्वयं पठितं। ततः वृद्धेर्वृधुषि भावो वक्तव्यः इति वार्तिकान्तरञ्च अस्माभिः पठितं। तत्र वार्धुषिकः इति रूपम् अस्माभिः साधितं। नाम वृद्धिशब्दस्य स्थाने तत्र ठगिपरतः वृधुषि इति भावः, वृधुषि इति आदेशो भवति इत्यर्थः। सम्यक्। ततश्च तत्र अग्रिमं सूत्रम् अस्माभिः कुसीददशैकादशातिष्ठञ्ष्ठचौ इति पठितं खलु। तत्र गर्ह्यार्थाभ्यां कुसीददशैकादशाभ्यां नाम इति आभ्यां शब्दाभ्यां ठन् अपि च ष्ठच् इति एतौ प्रत्ययौ क्रमशः भवतः इति तस्य अर्थः अपि अस्माभिः दृष्टः। कुसीदं वृद्धिः, तदर्थं द्रव्यं कुसीदं, तत् कुसीदं प्रयच्छति यः सः कुसीदिकः भवति। स्त्रीलिङ्गे तु कुसीदिकी इति भवति। तत्र दशैकादश इति शब्दस्य विग्रहोऽपि दृष्टः। तत्र एकादशार्थत्वात् एकादश, ते वस्तुतः दश च, ते च वस्तुतः दश च इति विग्रहे अकारान्तः अकारः इति इति समासान्तः प्रत्ययः अपि तत्र निपातितः भवति सूत्रे एव। अतः दशैकादश इति शब्दः अकारान्तः साधितः भवति। तत् प्रयच्छति गर्ह्यतया, सः दशैकादशिकः भवति पुल्लिङ्गे, स्त्रीलिङ्गे तावत् दशैकादशिकी इति भवति। सम्यक्।
ततः दशैकादशान् प्रयच्छति इति उत्तमर्णः एव अत्र तद्धितार्थः भवति। नाम तद्धितार्थेन यद्रूपम् अत्र निर्मितं भवति तेन अधमरणार्थः न गम्यते, परन्तु उत्तमरणार्थः एव गम्यते इति अपि अस्माभिः तत्र मूले एव काचित् स्पष्टता विहिता। सम्यक्। एतावान् विषयः अस्माभिः गतपाठे पठितः। गतपाठस्य अन्तिमा पङ्क्तिः तावत् इत्थम् अस्माभिः दृष्टा। विग्रहवाक्ये यथा उत्तमर्णः प्रधानत्वेन निर्दिश्यते तथा समासेपि उत्तमर्ण एव ऋणदाता एव उत्तमर्ण एव अर्थात् ऋणदाता एव तद्धितार्थः प्रधानभूतः अत्र भवति इति तत्र तस्य अर्थः अस्माभिः दृष्टः। समीचीनं। ततः तत्र अयम् आसीत् तद्धितेषु प्राग्वहतीयप्रकरणस्य अथवा ठगधिकारप्रकरणस्य अस्य षष्ठः पाठः। अधुना तावत् सप्तमः पाठः अस्य प्रकरणस्य तत्र आरब्धः भवति। तत्र ठगधिकारप्रकरणस्य अथवा प्राग्वहतीयप्रकरणस्य अस्य सप्तमे पाठे आदौ अस्माभिः यत् सूत्रं पठनीयं तद्धि एवं तद्वर्तते उञ्छति इति। तत्र सूत्रे एकमेव पदं भवति, उञ्छति इति तावदेव। तच्च क्रियापदं भवति। तत्र उञ्छ इति धातोः लटि प्रथमपुरुषस्य एकवचने उञ्छति इति क्रियापदं तत्र भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् सूत्रात् तत् इत्यनुवर्तते। ततः औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वम् अपि अत्र अनुवर्तते। समीचीनं। ततः तत्र सूत्रार्थः कर्तव्यः। मूले तावत् साक्षात् उदाहरणमेव दत्तं, वयं सूत्रार्थं व्याख्यायां द्रष्टुं शक्नुमः। तत् इति द्वितीयान्तम् अनुवर्तते। तदुक्तमेव। उञ्छति इत्यर्थे द्वितीयान्तात् ठगित्यर्थः। नाम द्वितीयान्तात् तत् अर्थात् तत् उञ्छति इत्यस्मिन् अर्थे द्वितीयान्तात् ठक् प्रत्ययः भवति इत्यर्थः। उञ्छशब्दस्य अर्थं कथयति। किं कथयति? भूम्यां निपातितस्य व्रीह्यादेः कणशः आदानम् उञ्छः इति। व्रीह्यादयः यथा भूमौ पतिताः भवन्ति खलु, तान् कणान् वयं कणशः एकम् एकं कणम् आदाय उत्थापयामः, सङ्कलयामः, पात्रविशेषे रक्षामः, स्थापयामः। सा प्रक्रिया नाम एकैकस्य कणस्य चयनम् अथवा उत्थापनम्, आदानम् अर्थात् स्वीकरणं उञ्छः इत्युच्यते। समीचीनं। तर्हि उदाहरणं तत्र प्रस्तूयते मूले। पश्यन्तु। बदराणि उञ्छति बादरिकः इति। बदराणि यः उञ्छति नाम तदेव एकैकस्य बदरस्य बदरं नाम फलविशेषः। तस्य उञ्छनं यः करोति सः बादरिकः भवति। समीचीनम्। अपि च तत्र अन्यानपि शब्दान् वयम् अत्र स्वीकर्तुं शक्नुमः। बदर इत्येकमेव शब्दः, एकैव शब्दः स्वीकर्तव्यः इति तु नास्ति। तण्डुलान् उञ्छति इति ताण्डुलिकः, मुद्गान् उञ्छति इति मौद्गिकः, एवं खलु इति स्यात् इति सद्यः एतावत् दृष्ट्वा भाति। अयमेव विशेषः, एतावानेव विशेषः अस्मिन् सूत्रे वर्तते।
अग्रिमं सूत्रम् इदानीं पठ्यते। सूत्रं वर्तते रक्षति। इदमपि रक्ष इति धातोः लटि प्रथमपुरुषस्य एकवचने क्रियापदं भवति। समीचीनम्। तत्र उच्यते अस्मिन् अर्थे द्वितीयान्तात् ठग् इत्यर्थः। कथमयमर्थः आगतः इति चेत् तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् तदित्यनुवर्तते। औत्सर्गिकः ठक् अत्र लभ्यते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अत्र प्राप्यते। सम्यक्। अतः अत्र ठक् इति प्रत्ययः भवति। समीचीनं। द्वितीयान्तात् कस्मिन् अर्थे? रक्षति इत्यस्मिन् अर्थे। तर्हि उदाह्रियते तत्र पश्यन्तु किं समाजं रक्षति सामाजिकः। यः समाजं रक्षति सः सामाजिकः भवति। तर्हि देशं रक्षति सः देशिकः इत्यपि स्याद् वा? चिन्तनीयम्। अस्य अपवादादिकं द्रष्टव्यम्। अपवादादिकं किमपि नास्ति तर्हि कर्तुं शक्यते। दैशिकः इति भवेत्। ग्रामं रक्षति ग्रामिकः, रक्षति इत्यस्मिन् अर्थे। अपि च तत्र मण्डलं रक्षति माण्डलिकः। एवम् अन्यानि अपि रूपाणि वक्तुं शक्नुयाम इति। सम्यक्। एतावानेव विशेषः एतत् सूत्रगतः भवति। तदधुना अग्रिमं सूत्रम् अत्र पठ्यते। तच्च एवं शब्ददर्दुरं करोति इत्यस्ति। तत्र शब्ददर्दुरम् इति एकं पदं वर्तते। द्वितीयान्तं, द्वितीयाविभक्तेः एकवचनान्तं। करोति इति डुक्रियकरणे इति धातोः आत्मनेपदे लटि प्रथमपुरुषे एकवचने क्रियापदं भवति करोति। सम्यक्। तत्र शब्दश्च दर्दुरश्च। शब्ददर्दुरं तत् तत्र शब्ददर्दुरम् इति अत्र समाहारद्वन्द्वः वर्तते। अतः समाहारद्वन्द्वे नपुंसकलिङ्गे द्वितीयाविभक्तेः एकवचनम् इदं भवति शब्ददर्दुरं। सम्यक्। प्रकृते तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् सूत्रात् तत् इत्यनुवर्तते। प्राग्वहतेष्ठक् इत्यस्मात् ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते अत्र अधिकारसूत्राणि अनुवर्तन्ते। समीचीनम्। मूले तावत् साक्षात् उदाहरणं दत्तं। वयम् अर्थं पश्यामः। व्याख्यातारं पश्यन्तु। शब्दं करोति दर्दुरं करोति इति विग्रहे द्वितीयान्तात् ठक् इत्यर्थः। नाम द्वितीयान्तात् ठक् इति प्रत्ययः भवति। सम्यक्। तत्र उदाह्रियते किं? प्रथमम् उदाहरणं पश्यन्तु मूले। शब्दं करोति शाब्दिकः। यः शब्दं करोति सः शाब्दिकः भवति। एवं खलु? तर्हि अत्र विशेषः दत्तः अस्ति। यः कोऽपि शब्दं करोति सः शाब्दिकः भवति इति नास्ति। तत्र व्याख्याता किञ्चित् कथयन्नस्ति। इह शब्दविषये प्रकृतिप्रत्ययविभागपूर्वकज्ञाने करोतिर्वर्तते। नाम अत्र करोति शब्ददुर्दरं करोति नाम करोति इति अर्थः अत्र कस्मिन् कृधातोः अत्र कः अर्थः ग्राह्यः? शब्देन सम्बन्धः यदा वर्तते तदा तद् कथयति। नाम इह शब्दविषये प्रकृतिप्रत्ययविभागपूर्वकज्ञाने नाम प्रकृतिप्रत्ययविभागपूर्वकं ज्ञानं यस्य वर्तते तादृशं प्रकृतिप्रत्ययविभागपूर्वकं शब्दं यः करोति सः शाब्दिकः। तादृशे च अर्थे एव अत्र करोतिः अर्थात्
ष्टिपानिर्देशः तत्र व्याख्याता कृतः वर्तते। करोतिः वर्तते, करोतिर्वर्तते, अर्थात् कृ इति धातुः अस्ति इत्यर्थः। समीचीनम्। अग्रे उच्यते व्याख्यानात् तेनेह न इति। शब्दं करोति खरः तर्हि खरः अर्थात् गर्धभः सोऽपि शब्दं करोति खलु, तर्हि सोऽपि शाब्दिकः खलु स्यात्? न, तथा अर्थः नास्ति अत्र। तत्तु प्रकृतिप्रत्ययविभागपूर्वकं शब्दस्य ज्ञानम् आवहति यः सः वस्तुतः शाब्दिकः भवति। अन्यथा खरबिडालादयः अपि शाब्दिकाः स्युः। अन्यथा तर्हि शाब्दिक इति उच्चारिते सति अयं वैयाकरणो वा अथवा खरो वा इति अर्थबोधः न जायेत। तस्य सम्यक्तया मुखम् अवलोक्यैव अर्थबोधः जायेत। आम्, ओह्, अयं वैयाकरणः कश्चन, अतः शाब्दिकः। अन्यथा खरो वा बिडालो वा शाब्दिको वैयाकरणो वा यः कोऽपि वा तथा न ज्ञायेत। अतः तत्र सिद्धान्तः कृतः। अयं सिद्धान्तः भाष्ये उक्तः स्याद्वा इति सकृत् द्रष्टव्यम्। अस्तु, उदाहरणान्तरं दार्दुरिकः इति कथयति। तत्र कथं विग्रहः? शब्द दर्दुरं करोति, दर्दुरं करोति इति विग्रहः। दर्दुरशब्दस्य कोऽर्थः कथयति? दर्दुरस्तो यदेभेके वाद्यभाण्डाद्रिभेदयोः दर्दुरा चण्डिकायां स्यात् पामजाले तु दर्दुरम् इति विश्वः। इह यथायोग्यम् अन्वयः। नाम यथायोग्यं नाम तत्र एते नाम दर्दुरशब्दस्य एते अर्थाः स्वीकर्तुं शक्यन्ते। अत्र ये केऽपि अर्थाः अत्र प्रदत्ताः वर्तन्ते। भेकः इत्यपि अर्थः भवति एकः, अर्थात् मण्डूकः इत्यपि अर्थः भवति। पश्यन्तु, वाद्यं, भाण्डम्, अर्द्रि, चण्डिका, दर्दुरा, चण्डिका अपि भवति। पामजालः इत्यपि अर्थः भवति। तोयदः, तोयदः नाम मेघस्य नाम, सः एव तोयम् अर्थात् जलं ददाति यः, तोयं ददाति यः स तोयदः। एतावन्तः अर्थाः वर्तन्ते। तर्हि तादृशं दर्दुरं तस्य विभिन्नान् अर्थान् स्वीकर्तुं शक्नुमः। तत् करोति यः सः दार्दुरिकः भवति। सम्यक् इति अस्य अपरस्य उदाहरणस्य अर्थः अत्र अस्माभिः ज्ञेयः। समीचीनं भवतु। ततः परम् अत्र अग्रिमं सूत्रं भवति। सूत्रम् एवम् अस्ति। आम्, पक्षिमत्स्यमृगान् हन्ति इत्यस्ति। तत्र पक्षी च मत्स्यश्च मृगश्च, अथवा बहुत्वे अपि कर्तुं शक्यते। पक्षिणश्च मत्स्याश्च मृगाश्च, पक्षिमत्स्यमृगाः, तान् पक्षिमत्स्यमृगान् द्वितीया विभक्तेः बहुवचनम् इदं भवति इति वयं जानीमः। ततः हन्ति, हन्ति इति तत्र क्रियापदं भवति। समीचीनं। हन् धातोः लटि प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। हन्ति, हतः, घ्नन्ति बहुवचने घ्नन्ति इति रूपं भवति। समीचीनं। तर्हि तत्र किं किम् अनुवर्तते तद् द्रष्टव्यम्। तत्प्रत्यनुपूर्वमी प्लोमसामकूलम् इत्यस्मात् तत् इत्यनुवर्तते। औत्सर्गिकः ठग् अनुवर्तते। प्राग्वहतेष्ठक् इति प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अत्र प्राप्नोति। समीचीनम्। ततः अत्र अर्थः सूत्रस्य कर्तव्यः। व्याख्यातारं पश्यन्तु।
अस्मिन् अर्थे पक्ष्यादिशब्देभ्यः द्वितीयान्तेभ्यः ठग् इत्यर्थः। एवं खलु। पक्ष्यादिशब्देभ्यः द्वितीयान्तेभ्यः द्वितीयान्तेभ्यः द्वितीयान्तः शब्दाः एते ग्राह्याः ये सूत्रे परिगणिताः। पक्षिन् मत्स्य मृगा इति। पक्षिन् इति प्रथमः नकारान्तः शब्दः। समीचीनम्। अर्थात् पक्षिणः हन्ति, मत्स्यान् हन्ति, मृगान् हन्ति इत्यस्मिन् अर्थे ठक् प्रत्ययो भवति इत्यर्थः द्वितीयान्तात्। सम्यक्। अग्रे उच्यते स्वरूपस्येति। मूले पश्यन्तु। स्वरूपस्य पर्यायाणां विशेषणानां च ग्रहणं। नाम प्रकृते एते त्रयः शब्दाः ये सूत्रे पठिताः खलु, पक्षिन् मत्स्य मृग, एतेषां स्वस्य रूपस्यापि ग्रहणं भविष्यति। स्वं रूपं शब्दस्य शब्दसंज्ञा। अपि च एतेषां पर्यायशब्दानामपि अत्र ग्रहणं करिष्यते। यतः एतत् पर्यायवाचिनः शब्दाः ये सन्ति तेभ्योऽपि तत् हन्ति, तेभ्योऽपि एतान् हन्ति इत्यस्मिन् अर्थे ठक् प्रत्ययः विवक्षितः, अपेक्षितः। सम्यक्। अपि च विशेषाणां पर्यायाणां विशेषाणां च ग्रहणम्। अर्थात् तद् विशेषवाचकानामपि ग्रहणम् अत्र भविष्यति। तद् विशेषवाचकाः के, ते ज्ञास्यन्ते। उदाहरणे नाम एतादृशाः अन्येपि विशेषाः यदि केचन सन्ति तान् हन्ति इत्येतस्मिन् अर्थे अपि तत्र अयं ठक् प्रत्ययो भवति इति अत्र उच्यमानं वर्तते। तर्हि तत्र उदाह्रियते इदानीं क्रमशः। अग्रे व्याख्याता किं कथयन्नस्ति तदपि पश्यामः। पक्षिमत्स्य मृगशब्दैः तत्तत्स्वरूपाणां पर्यायाणां तद्विशेषवाचिनां च ग्रहणमित्यर्थः। कथयति स्वं रूपम् इति सूत्रभाष्ये तथोक्तेरिति भावः। स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रे भाष्ये तथा उक्तं वर्तते। पक्षिमत्स्य मृगान् हन्ति। अग्रे उच्यते मीनस्यैवेति। मूले मत्स्यपर्यायेषु मीनस्य एव कथयति। इदमपि प्रायः वार्तिकमेव वा सिद्धान्ततया लिखितमस्ति। भाष्यात् सिद्धान्तं स्वीकृत्य इदं वचनत्वेन लिखितमस्ति। वार्तिकं वा अथवा सामान्यं वचनं भाष्ये वा तद् द्रष्टव्यम्। अस्तु। किं कथयति? मत्स्यपर्यायेषु मीनस्य एव ग्रहणं, न तु अनिमिषादिशब्दानाम् इत्यर्थः। एवं खलु। अनिमिषादयः शब्दाः अपि तत्र मीनपदवाच्याः भवन्ति, मीनशब्देन व्यवह्रियन्ते, तेषाम् अत्र ग्रहणं न भवति। अत्र तु मत्स्यशब्देन पर्यायशब्दः केवलः एकः मीनशब्दः एव अत्र गृहीष्यते। मत्स्यशब्दस्य अन्ये अनिमिषादयः शब्दाः ये वर्तन्ते तेषां तु अत्र ग्रहणं न भविष्यति। अयमपि नियमः कश्चन कृतः। अर्थात् मत्स्यशब्दस्य पर्यायत्वेन एक एव शब्दः अत्र ग्राह्यः, सः मीन, तावदेव। समीचीनम्। कथयति? इदमपि संरूपम् इत्यत्र भाष्ये स्थितम्। आम् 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 आम्। इदमपि प्रायः वार्तिकत्वेनैव तत्र संरूपं शब्दस्य शब्दसंज्ञा इत्यत्रैव भाष्यकारेण एव इदमपि उक्तं वर्तते। सम्यक्। तस्य उदाहरणमग्रे दास्यते। इदानीं क्रमशः उदाहरणानि यच्छति। पक्षिणो हन्ति पाक्षिकः। कथयति? स्वरूपस्य उदाहरणम्। इदमुदाहरणं स्वरूपस्य वर्तते। सम्यक्। तत्र पक्षिन् इति शब्दात् ठकि सति पाक्षिक इति रूपं भवति। पक्षिन् ठक्, ठस्य इकादेशः। पक्षिन् इक आदिवृद्धिः, पाक्षिन् इक तिलोपः, पाक्षि इक पाक्षिक
सुप्रत्ययः सस्य रुक्ते विसर्गे सति पाक्षिकः। भिन्नार्थे कदाचित् ठका इदमेव रूपम् अपि सिद्ध्येत्। यथा पाक्षिकम् अनुष्ठानम् इदं पक्षे भवं पाक्षिकं। परन्तु प्रकृते तु अर्थः वर्तते तद्धन्ति, अर्थात् पक्षिणः हन्ति। अग्रे कथयति शाकुनिकः, तत्र व्याख्याता कथयति शाकुनिक इति तु पक्षिपर्यायस्य पक्षिशब्दस्य पर्यायवाचकः शब्दः शकुनी भवति खलु। अतः तत्र तद् शकुनीन् हन्ति, पुल्लिङ्गे भवति सः शब्दः, शकुनीन् हन्ति अथवा शकुनीं हन्ति यः सः शाकुनिकः भवति। शकुनि ठक् इकादेशः आदिवृद्धिः शाकुनिकः। मांसाहारिणः कुर्वन्ति खलु एतादृशं कुकृत्यं, जीवानां प्राणिनां हननं कुर्वन्ति चेत् अस्माभिः तु शब्दानाम् अन्वाख्यानं खलु कर्तव्यं, तावदेव। अयं धर्मः इति न चिन्तनीयं। पाणिनिसूत्रे उच्यते यत् पक्षिणः यः हन्ति सः पाक्षिकः भवति, अतः अस्माभिरपि पक्षिणः मारणीयाः इति न। यतः यैः शब्दैः दुष्टार्थः अवगतः भवति, यैः शब्दैः साधुरर्थो वा अवगतः भवति, तत् सर्वविधस्यापि शब्दस्य अन्वाख्यानं व्याकरणं करोति, तावदेव। अस्तु, मायूरिकः पक्षिविशेषस्य, अर्थात् उक्तं खलु तत्र वार्तिके स्वरूपस्य पर्यायाणां विशेषाणां च, तत्र पक्षिषु अपि अथवा तत्र पर्यायेषु अपि विशेषशब्दाः ये वर्तन्ते। तर्हि पक्षिविशेषस्य नाम मयूरः इति पक्षिविशेषः भवति, पक्षिषु अपि अतिविशिष्टः भवति। तर्हि तत्र मयूरान् हन्ति यः सः मायूरिकः, मयूरशब्दात् ठकि सति इकादेशः आदिवृद्धिः अलोपे सति मायूरिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। तथा अग्रे तत्र उच्यते मात्सिकः, मैनिकः, शाकुलिकः इत्यपि वर्तते किल। इति क्रमेण स्वरूपपर्यायविशेषणानाम् उदाहरणम् इति, एवं खलु। मूले इमानि उदाहरणानि दत्तानि सन्ति खलु। तत्र मात्सिकः, मीन् शब्दस्य मात्सिकः आम्, मत्स्य एतावता अस्माभिः पक्षी शकुनि आम्, पक्षी तत्र सूत्रम् अस्ति अस्माकं पक्षी मत्स्यमृगान् हन्ति, एवं खलु। पक्षी मत्स्यमृगान् हन्ति, तर्हि पक्षी इत्यस्य उदाहरणं स्वीकृतमेव, तस्य पर्यायवाचिनः अपि स्वीकृतं शाकुनिकः, तस्य पक्षिविशेषवाचकस्यापि मायूरिकः इति उदाहरणं स्वीकृतम्। मत्स्य शब्दः सूत्रे पठितः, अतः तस्मात् उदाहरणं मत्स्यान् हन्ति इति मात्सिकः, मत्स्य इति शब्दात् ठकि सति मात्सिकः इति रूपं भवति। सम्यक्। तत्पर्यायवाचकः शब्दः मीनः, मीन इति स्वीकृतः, अतः मीनान् हन्ति इति मैनिकः इति भवति। ततः शकुलीन् हन्ति, एवं खलु। तत्र शकुलिः, शकुनिः इति न, शकुलिः त्वरया वेगेन जले तरणं कुर्वन्ति, वेगेन जले गमनं कुर्वन्ति ये मीनाः, ते मीनाः शकुलिपदवाच्याः भवन्ति, अतः तान् शकुलीन् हन्ति। नैव शकुलिपदवाच्यः न, शकुलपदवाच्यः भवति, शकुलः न तु शकुली, शकुलः इति। तर्हि तान् शकुलान् हन्ति इत्यस्मिन् अर्थे शकुल इत्यस्मात् शब्दात् द्वितीयान्तात् ठकि सति शाकुलिकः इति रूपं सिद्धं भवति। सम्यक्। तदेव कथयति। इति क्रमेण
इति क्रमेण स्वरूपपर्यायविशेषणानाम् उदाहरणम् इदं भवति इत्यर्थः। सम्यक्। पक्षी मत्स्य मृग, इदानीं मृगशब्दविषये कथयति, तत्र स्वरूपात् उदाहरति किं, मार्गिकः, एवं खलु, मृगान् हन्ति इति मार्गिकः। तत्पर्यायवाचिनः कथयति किं, हारिणिकः, नाम हरिणान् हन्ति इति हारणिकः। तद्विशेषवाचकात् कथयति सारङ्गिकः, सारङ्गान् हन्ति इति सारङ्गिकः इति क्रमेण कथयति। इति क्रमेण स्वरूपपर्यायविशेषणानाम् उदाहरणम्, अर्थात् स्वरूपवाचकात् पर्यायवाचकात् तद्विशेषवाचकाच्च ठकः उदाहरणम्। क्रमेण इमानि अपि उदाहरणानि अत्र सम्भवन्ति। इमानि अपि तत्र मूलेऽपि प्रदत्तान्येव, मार्गिकः, हारिणिकः, सारङ्गिकः इत्येवम्। समीचीनम्। इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। ततः अग्रिमम् उदाहरणम् अत्र, अग्रिमं सूत्रम् अत्र उपस्थाप्यते, तच्च एवम्। परिपन्थञ्च तिष्ठति इत्युच्यते। तत्र परिपन्थम् इति एकं पदं वर्तते। परिपन्थ इति शब्दस्य द्वितीयाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तिष्ठति, ष्ठागतिनिवृत्तौ इत्यस्य धातोः लटि प्रथमपुरुषस्य एकवचने तिष्ठति इति रूपं भवति। सम्यक्। तत्र अस्मादिति नाम इति अग्रे उच्यते, परन्तु सूत्रार्थकरणाय अत्र किं किम् अपेक्षितं तदपि ग्राह्यं। समीचीनं। तत्र कथयति, तत्र किं किम् अनुवर्तते इति पश्यामः। तत्प्रत्यनुपूर्वमीपलोमसामकूलम् इत्यतः तत् प्राग्वहते ष्ठक् इति औत्सर्गिकः ठक् प्रत्ययः, परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वाः, ये ते अपि सर्वे अत्र यथा यथम् अनुवर्तन्ते। समीचीनम्। ततश्च सूत्रार्थः कर्तव्यः। तत्र मूले उक्तम् अस्माद्वितीयान्तात्, अस्मादिति, तत्र व्याख्याता कथयति अस्मादिति परिपन्थशब्दादित्यर्थः, चकारात् हन्ति इत्यनुकृष्यते। हन्ति इत्यस्यापि अत्र अनुवर्तनं भवति खलु, च ग्रहणसामर्थ्यात् हन्ति इत्यपि अत्र आगच्छति, तदपि स्मर्तव्यं। पक्षिमत्स्य मृगान् हन्ति इत्यस्मात् तदाह तिष्ठति हन्ति चेति। मूले पश्यन्तु सूत्रार्थम् अस्मात् द्वितीयान्तात्, अस्मात् कस्मात्, परिपन्थ इत्यस्मात् शब्दात्, तत्रापि कीदृशात्, द्वितीयान्तात्, नाम द्वितीयान्तं तदपेक्षितं। तिष्ठति हन्ति, तिष्ठति हन्ति च इत्यर्थे ठक् स्यात्, नाम तिष्ठति अपि च हन्ति इत्यनयोः अर्थयोः ठगिति प्रत्ययो भवति इत्यर्थः। सम्यक्। ततः अपि अन्यदपि तत्र उच्यते किमपि, नैव, सूत्रार्थः स्पष्टः। इदानीम् उदाहरणमुच्यते। तत्र किं कथ्यते पश्यन्तु। पन्थानं वर्जयित्वा व्याप्य वा तिष्ठति पारिपन्थिकश्चौरः। एवं खलु, परिपन्थं तिष्ठति इत्यस्मिन् अर्थे पारिपन्थिकश्चौरः इति उदाहरणम्। एवं खलु। अतः तत्र कथयति, व्याख्याता तत्र कथयन्नस्ति, एतेन अपरिवर्जने इति परेः कर्मप्रवचनीयत्वे
पञ्चम्यपाङ् परिभिः पञ्चम इति पञ्चम्याम् अपपरिबहिरञ्च वः पञ्चम्या इति अव्ययीभावसमासः सूचितः। एतादृश अर्थकरणेन, एतादृश विग्रहात्मक अर्थकरणेन मूले नाम अस्माद् तत्र परिपन्थानं वर्जयित्वा व्याप्य वा तिष्ठति सः पारिपन्थिकश्चौरः भवति। परिपन्थम् इत्यत्र अव्ययीभावसमासो भवति इत्यर्थः। सम्यक्। व्याप्य वेति इत्यस्य अर्थं कथयति। एतेन नाम व्याप्य इत्यनेन नाम नाम अव्ययीभावसमासः पन्थानं वर्जयित्वा एतावता एव वाक्यस्य अंशेन अत्र अव्ययीभावः वर्तते इति ज्ञायते। सर्वाणि अपि सूत्राणि पूर्वं पठितानि सन्ति अस्माभिः। कानि? अपपरीवर्जने पञ्चम्यपाङ् परिभिः अपपरिबहिरञ्च वः पञ्चम्या इत्यादीनि। समीचीनम्। ततः व्याप्य वेति तत्र अपरः अपि अर्थः उक्तः खलु तस्मिन्नेव वाक्ये। पन्थानं वर्जयित्वा इति वा पन्थानं व्याप्य वा तिष्ठति इति वा कथयति। एतेन नाम व्याप्य इति एतादृश अर्थकथनेन सर्वतः शब्दपर्यायस्य परे परिगतः पन्थाः इति प्रादिसमासे परिपन्थशब्दः इति सूचितम्। सर्वतः शब्दपर्यायस्य परिपन्थं न परि इत्यनेन सर्वतः इति स्वीक्रियते। सर्वतः शब्द पर्यायस्य परेः परि इत्यस्य परेः इत्यत्र विसर्गोऽपि योजनीयः वा इति भाति व्याख्यायां। परेः परिगतः पन्थाः इति प्रादिसमासे परिपन्थशब्दः इति सूचितम् इति। नाम अयं परिपन्थशब्दः अव्ययीभावसमासे अपि सिद्धः भवति। तत्पुरुषस्य भेदविशेषे प्रादिसमासे अपि अयं सिद्धः भवति। समासद्वयम् अत्र भवति नाम अर्थभेदेन समासद्वयम् एवं खलु। पन्थानं वर्जयित्वा इति यदि कथयति तर्हि तत्र तदेव अपपरिवर्जने पञ्चम्यपाङ् परिभिः अपपरिबहिरञ्च वः पञ्चम्या इत्यादि सूत्र व्यवस्थया अव्ययीभावः अत्र वर्तते इति बोध्यं। सम्यक्। इतरथा अत्र नाम सर्वतः शब्दपर्यायस्य अस्य अभिप्रायः एवं नाम परिशब्दस्य अत्र सर्वतः इत्यर्थः वर्तते। अतः एतादृश अर्थः अस्य परिशब्दस्य यदा गृहीतः भवति तर्हि परिगतः पन्थाः परिपन्थम् अथवा परिपन्थ इति शब्दः तत्र सिद्धः भवति। तत्र परिगतः इत्यस्मिन् अर्थे परि इति उपयुक्तः वर्तते। प्रादिसमासः भवति परि इति प्रादिष्वेव अन्तर्भवति इति कृत्वा समीचीनम्। ततः अग्रे कथयति अव्ययीभावप्रादिसमासो वेत्यपि बोध्यं। तदेव अत्र अव्ययीभावसमासः अथवा प्रादिसमासः भवितुम् अर्हति अर्थभेदेन। कथयति उभयथापि क्रियाविशेषणत्वात् द्वितीयान्तत्वं नाम अत्र अव्ययीभावसमासः वा स्वीक्रियताम् अथवा तत्र अव्ययीभावसमासः स्वीक्रियताम् अथवा तत्पुरुषसमासो वा स्वीक्रियताम् उभयथापि अत्र क्रियाविशेषणत्वात् द्वितीयान्तं परिपन्थम् इत्यस्य शब्दस्य अवगन्तव्यम्। समीचीनम्। अग्रे कथयति निपातनात् पन्थादेश इति मूले पश्यन्तु। निपातनात् पन्थादेशः अन्यथा पन्थ इति शब्दः भवति वा न खलु। कथयति नेदं प्रत्ययसंनियोगेन निपातनं किन्तु ततः अन्यत्रापि परिपन्थशब्दोऽस्ति इति इदमेव सूचयितुं प्रकृतेः अपि द्वितीयोच्चारणमिति वृत्तिकृतः इति कथयति। नाम प्रत्ययसंयोगेन इदं निपातनं वर्तते इति नास्ति। नाम समासान्तप्रत्ययः अत्र नास्ति। समासान्तप्रत्ययराहित्यं
नित्यम् इदं निपातनमत्र कृतं वर्तते। कथयति किन्तु ततः अन्यत्रापि नाम समासान्तप्रत्ययात् प्रत्ययान्तात् अन्यत्रापि परिबन्धशब्दः अस्ति। परिबन्धशब्दो भवति, सः शब्दः प्रयुज्यते इदमेव सूचयितुं नाम एतत् सिद्धान्तम् अथवा एतं विषयं सूचयितुं प्रकृतेः अपि द्वितीयान्तोच्चारणम् इति वृत्तिकृतं नाम प्रकृतेः अपि अत्र द्वितीयोच्चारणं नाम द्वितीयाविभक्तेः नाम प्रकृतेः अपि द्वितीयाविभक्तेः एव अत्र उच्चारणं वर्तते इति वृत्तिकृतः कथयन्ति। काशिकाकारादयः कथयन्ति इत्यर्थः। एवं खलु सैद्धान्तिकः कश्चन विशिष्टः विचारः अत्र कृतः तावदेव। अस्तु, कथयति इदमेव अभिप्रेत्य विग्रहं दर्शयति नाम एतत् सिद्धान्तम् अभिप्रेत्यैव अत्र इत्थं विग्रहः प्रदर्श्यते। कथं परिपन्थं तिष्ठति इति। परिपन्थं हन्ति आदौ परिपन्थं तिष्ठति आम् तत्र परिपन्थं तिष्ठति इति अयं विग्रहः मूले क्व कृतः? एवं खलु परिपन्थं हन्ति पारिपान्थिकः इति एकं साधितं खलु। आमामां ततः पूर्वं परन्तु परिपन्थं तिष्ठति इति साक्षात् तु न उक्तं खलु। आम् उक्तं पूर्वम् उक्तं खलु। पश्यन्तु, पन्थानं वर्जयित्वा व्याप्य वा तिष्ठति पारिपन्थिकश्चौरः। तर्हि अत्र विग्रहः वस्तुतः कथं ज्ञातव्यः नाम परिपन्थं तिष्ठति इत्येव विग्रहः कर्तव्यः अत्र। सः तु मूले तु विस्तरेण अर्थं कृत्वा विग्रहं प्रदर्शितवान्, तावानेव विशेषः। अतः परिपन्थं तिष्ठति इत्यस्मिन् अर्थे, परन्तु कथं तिष्ठति तदेव नाम पन्थानं वर्जयित्वा व्याप्य वा नाम वञ्चयित्वा, ये पथिकाः आगच्छन्ति तान् वञ्चयित्वा पथः त्यागमेव कृत्वा क्वचित् पथः वामभागे दक्षिणभागे वा तत्र स्थित्वा यदा आगमिष्यन्ति तदा अहम् आक्रमणं करिष्यामि, सर्वं लुण्ठनं करिष्यामि इति मत्वा व्याप्य वा अथवा तस्य तावती शक्तिः अस्ति समग्रं पन्थानमेव सः अभिव्याप्य तत्र तिष्ठति। अतः अर्थद्वयमपि अत्र भवति परिपन्थं तिष्ठति इति विग्रहं यदि कुर्मः। यदा अर्थद्वयं खलु तत्र सूत्रे उक्तं वर्तते किम् अस्मात् नाम परिपन्थमिति द्वितीयान्तात् तिष्ठति अथवा हन्ति इत्यस्मिन् अर्थे ठक् प्रत्ययो भवति इत्युक्तं वर्तते। अतः तदनुगुणं प्रथमं रूपं पारिपन्थिकः चौरः इति उदाहरणं सिद्ध्यति परिपन्थं तिष्ठति इत्यस्मिन् अर्थे। सम्यक्। अपरमुदाहरणं तत्र दत्तं परिपन्थं हन्ति इति। एवं खलु तत्र परिपन्थं हन्ति इत्यस्य अर्थः नाम तदेव अव्ययीभावः यदि स्वीक्रियते तर्हि तत्र तस्मिन् पथि आगत्य हननं करोति। परिपन्थं हन्ति, तर्हि परिपन्थं हन्ति इति यदि उच्येत तत्रापि अस्ति तु द्वितीयान्तमेव परिपन्थम् इति, परन्तु अर्थः कः ग्राह्यः? अव्ययीभावः यदि स्वीकृतः तर्हि तु तदेव नाम उपचारात् अत्र अर्थः ग्राह्यो वा इति भाति। वा न वा? नाम तत्र मार्गे नाम परिपन्थे ये सन्ति यात्रिणः अथवा पथिकाः वर्तन्ते तान् हन्ति, तेषां मारणं करोति। सः अपि पारिपन्थिकः भवति इत्येवं रीत्या अर्थद्वयेन अत्र अस्माभिः स्पष्टता कर्तव्या भवति पारिपन्थिक इति शब्दस्य। यथा परिपन्थ इति शब्दात् ठकि सति इकादेशः आदिवृद्धिः अलोपः पारिपन्थ इक पारिपन्थिक सुप्रत्ययः सस्य ऋत्विसर्गः सति पारिपन्थिकः इति रूपं तत्र सिद्धं भवति इति भावः। सम्यक्।
एवं ततः एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं वयम् अत्र प्रविशामः। अग्रिमं च सूत्रं भवति माथोत्तरपदपदव्यनुपदन्धावति। पुनः वदामि माथोत्तरपदव्यनुपदन्धावति। मया पूर्वं पद इति वारद्वयम् उक्तं, तथा नास्ति। माथोत्तरपदव्यनुपदन्धावति, माथोत्तरपदव्यनुपदन्धावति इत्यस्ति सूत्रम्। स्पष्टतार्थं द्विः त्रिः उक्तं तावदेव। अस्तु, अत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। माथोत्तरपदव्यनुपदम् एतत् द्वितीयान्तं भवति, द्वितीयाविभक्तेः एकवचनान्तं पदं भवति। धावति, धावुगतिशुद्ध्योः इति धातोः तत्र लटि प्रथमपुरुषस्य एकवचने धावति इति रूपं भवति। सम्यक्। तत्र माथोत्तरपदव्यनुपदम्, अरे माथोत्तरपदव्यनुपदम्, अत्र पाठभेदः अस्ति वा इति, तदेव, अत एव अहं भ्रान्तः इति भाति। पदशब्दः द्विरस्ति वा इति, वारद्वयम् अस्ति। माथोत्तरपदव्यनुपदं धावति इत्येवं वर्तते। तर्हि अत्र अस्यां टीकायां काचित् न्यूनता वर्तते वा इति भाति। सत्यं सत्यं, विग्रहेण ज्ञास्यते। पश्यन्तु कथं विग्रहः। माथोत्तरपदञ्च पदवी च अनुपदञ्च। तर्हि पदवी इत्यस्य पद एकः अतिरिक्तः श्रूयते सूत्रे। अतः मोतीलाल् बनारसीदास् इति टीकायां माथोत्तरपद एतदनन्तरं तत्र पद इति एकं पद इति तत्र अतिरिक्तमपि योजनीयम्। अर्थात् पदवी अस्ति वस्तुतः तद्। अतः पदवी इत्यस्मात् पूर्वं पद इति एकम् अतिरिक्तमपि अस्माभिः योजनीयम्। तर्हि सूत्रं मया सम्यगेव उच्चार्यमाणम् आसीत्। तदेव विद्यार्थिदशारभ्य पारायणं कृतम्। अतः कथमेवं पारायणव्यत्यासः अनुभूतः, तत्रैव किञ्चित् संशयः जातः आसीत्। अतः किं वक्तव्यं, माथोत्तरपदपदव्यनुपदं धावति, एवं रीत्या सूत्रार्थः वक्तव्यः। आम्, तर्हि विग्रहः कथं। माथोत्तरपदञ्च पदवी च अनुपदञ्च माथोत्तरपदपदव्यनुपदन्। तत्र माथोत्तरपदम् इत्यत्र अपि विग्रहः वर्तते। कथं, माथ इति उत्तरपदं यस्य तत् माथोत्तरपदम्, अर्थात् माथ इति शब्दः उत्तरपदं भवति यस्य, तद् माथोत्तरपदमिति भवति इत्यर्थः। सम्यक्। प्रकृते तत्प्रत्यनुपूर्वमीपलोमसामकूलम् इत्यस्मात् सूत्रात् तद् इत्यनुवर्तते। अपि च औत्सर्गिकः ठगत्र लभ्यते। प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अत्र आयाति। सम्यक्। ततः प्रकृते सूत्रार्थः इदानीं कर्तव्यः वर्तते। मूले कथयति वा सूत्रार्थं? नैव, साक्षात् उदाहरणं कथयति। व्याख्यातारं पश्यन्तु, सः कथयन् अस्ति। माथोत्तरपद पदवी अनुपद एभ्यः द्वितीयान्तेभ्यः धावति इत्यर्थे ठगित्यर्थः। नाम एभ्यः द्वितीयान्तेभ्यः धावति इत्यस्मिन् अर्थे ठक् प्रत्ययो भवति इत्यर्थः। सम्यक्। तत्र कथयति माथपदं व्याचष्टे, नाम माथः नाम कः, तस्य व्याख्यानं करोति। कथयति माथः पन्था इति। मूले पश्यन्तु, दण्डाकारो माथः पन्थाः, दण्डमाथः। माथः वस्तुतः पन्थः इति भवति। कीदृशः पन्थः? यत् दण्डाकारः भवति, नाम यत्र वर्तुलानि न वर्तन्ते, साक्षात् दण्डाकारः एव साक्षात् गच्छति, क्वापि वर्तुलं नास्ति, तादृशः पन्थाः दण्डमाथः इत्युच्यते, अथवा तादृशः माथः दण्डमाथः इत्युच्यते। कथयति अग्रे, मथ्यते, गन्तृभिः आहन्यते,
इति व्युत्पत्तेरिति भावः। नाम एवं रीत्या माथशब्दस्य व्युत्पत्तिः क्रियते इति। दण्डमाथ इति कथयति शाकपार्थिवादिः। दण्डाकारः माथः दण्डमाथः अर्थात् तद् आकार इति उत्तरपदस्य लोपो भवति। केन? शाकपार्थिवादीनाम् उत्तरपदस्य शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति नियमात्। एवं खलु? अतः अत्र दण्डमाथ इति शब्दात् धावति इत्यस्मिन् अर्थे, तत्रापि द्वितीयान्तात्। तत् मूले पश्यन्तु कथं दण्डमाथं धावति दाण्डमाथिकं, नाम तादृशदण्डमाथं प्रति यः धावति, धावनं करोति, सः दाण्डमाथिकः भवति। सम्यक्। दण्डमाथशब्दात् ठक् प्रत्ययः, अन्यानि कार्याणि पूर्वत् भवन्तः जानन्ति एव। इकादेशः, ततः आदिवृद्धिः, अलोपः, दाण्डमाथ इक, दाण्डमाथिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति दाण्डमाथिकः इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः अग्रे कथयति पन्थानं धावतीति धावतेः गत्यर्थकत्वात् सकर्मकत्वं। पन्थानं धावति कथम् उच्यते? धावधातुः तत्र सकर्मको वा अकर्मको वा इत्येतत् सकर्मकः। नाम धावतेः धावधातुः तत्र गत्यर्थकः वर्तते, अतः सकर्मकत्वं तत्र भवति इति। अतः दण्डमाथं धावति इत्यादिषु दण्डमाथम् इत्यत्र द्वितीया अपि युज्यते। नाम कर्मणि द्वितीया इत्यनेनैव तत्र द्वितीया इत्यर्थः। समीचीनम्। ततः कथयति पादविक इति द्वितीयः शब्दः। माथोत्तरपदस्य तु उदाहरणं दृष्टं। द्वितीयः शब्दः कः? पदवी इति शब्दः। तत्र उच्यते पदवीं धावति इति विग्रहः। पदवी इत्यपि मार्ग इत्यस्य नामान्तरं भवति। अन्येपि अर्थाः वर्तन्ते, तेपि द्रष्टव्याः। परन्तु अन्येषु अर्थेषु धावनं कदाचित् न युज्येत। अतः युक्त्यर्थं स्वीकृत्यैव अत्र पदवी इति द्वितीया प्रयोक्तव्या। आम्, तर्हि पदवीं धावति इति पादविकः भवति। पदवी इति शब्दात् ठक् इकादेशः, आदिवृद्धिः, ईलोपः, पादव इक पादविक सुप्रत्ययः सस्य ऋत्वविसर्गे पादविकः इति सिद्ध्यति। सम्यक्। ततः आनुपदिकः इति तत्र उच्यते। अनुपदं धावति अर्थात् पृष्ठे पृष्ठे यः धावनं करोति कस्यचित्, सः आनुपदिकः भवति। तदेव तत्र विग्रहः उच्यते अनुपदं धावति इति विग्रहः। अनुपद इति शब्दात् द्वितीयान्तात् ठकि सति आदिवृद्धौ इकादेशे आदिवृद्धौ अलोपे सति आनुपदिकः इति रूपं भवति तत्र सिद्धं। समीचीनम्। ततः तत्र एतत् सूत्रगतः एतावानेव विशेषः अत्र भवति। सम्यक्। ततः अग्रिमं सूत्रमत्र वयं पश्यन्तः स्मः। तच्च भवति एवम् आक्रन्दाठञ्च। सूत्रे पदच्छेदः, पदपरिचयः आदौ कर्तव्यः। आक्रन्दात् इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तं भवति। ठञ् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। आम्, अत्र तत्र माथोत्तर एवं माथोत्तरपदपदव्यनुपदं धावति इत्यस्मात् सूत्रात् धावति इत्यनुवर्तते।
तत्प्रत्यनुपूर्वमीपलोमकूलम् इत्यस्मात् सूत्रात् तत् इत्यनुवर्तते। प्राग्वहते ठक् इत्यस्मात् औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इति एते सर्वेपि अत्र अनुवर्तन्ते। सम्यक्। ततः उच्यते अग्रे आक्रन्दशब्दात् नाम सूत्रार्थ उच्यमानः वर्तते व्याख्यात्र आक्रन्दशब्दात् द्वितीयान्तादित्यर्थः। आक्रन्दन्ति अस्मिन्निति आक्रन्दः आक्रन्दशब्दस्य व्याख्यानं कथयन् तत्र निर्वचनं कुर्वन् अस्ति। कोऽर्थः तस्य नाम आक्रन्दन्ति नाम समन्ता नाम तत्र क्रन्दनं कुर्वन्ति। आङ्ः बहवः अर्थाः भवितुम् अर्हन्ति। क्रन्दनं कुर्वन्ति यस्मिन् स्थानविशेषे सः आक्रन्दः इत्युच्यते। तदाह आक्रन्दो दुःखिनां रोदनस्थानमिति। मूले पश्यन्तु आक्रन्दं दुःखिनां रोदनस्थानम् इति। अपि च ततः पूर्वं सूत्रार्थे अपि अवधानं कुर्वन्तु। अस्मात् ठञ् स्यात् नाम ठञ् भवति चकारात् अत्र ठगपि स्वीक्रियते औत्सर्गिकः ठगपि अत्र भवति। चकारात् औत्सर्गिकः ठगपि भवति इति स्वरे विशेषः। रूपं तु समानमेव भविष्यति। समीचीनं। किमुक्तं ततः आक्रन्दम् अर्थात् दुःखिनां रोदनस्थानं धावति नाम तद् आक्रन्दं धावति अर्थात् तादृशं रोदनस्थानं धावति यः सः आक्रन्दिकः भवति इति। तर्हि तत्र आक्रन्द इत्यस्मात् शब्दात् ठक् तस्य इकादेशः पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः आक्रन्द इक दकारोत्तरवर्धनः अकारस्य लोपः आक्रन्द इक आक्रन्दिक सुप्रत्ययः सस्य ऋत्विसर्गे सति आक्रन्दिकः इति सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रे सूत्रं वर्तते पदोत्तरपदं गृह्णाति। प्रकृतसूत्रस्य पदच्छेदं पश्यामः। पदोत्तरपदम् इति एकं पदं वर्तते द्वितीयाविभक्तेः एकवचनान्तं वर्तते। गृह्णाति इति ग्रह उपादाने इति धातोः लटि प्रथमपुरुषस्य एकवचने क्रियापदं भवति। पदोत्तरपदम् इत्यत्र विग्रहः द्रष्टव्यः। पदम् उत्तरपदं यस्य तत् पदोत्तरपदम् अर्थात् पदम् इति शब्दः उत्तरपदं यस्य तत् पदोत्तरपदं भवति। तत् गृह्णाति इत्यस्मिन् अर्थे ठक् भवति इति अर्थः वक्ष्यते। अत्र तत्प्रत्यनुपूर्वमेपूर्वं इत्यस्मात् सूत्रात् तत् औत्सर्गिकः ठक् प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धिताः समर्थानां प्रथमाद्वा इत्येतच्च अत्र अनुवर्तते। तदेव व्याख्याता कथयति पदशब्दः उत्तरपदं यस्य तस्मात् द्वितीयान्तात् गृह्णाति इत्यर्थे ठक् स्यात् इत्यर्थः। एवं खलु। उदाह्रियते तत्र पश्यन्तु। पूर्वपदं गृह्णाति पौर्वपदिकः उत्तरपदं गृह्णाति औत्तरपदिकः। तर्हि तत्र पूर्वपद इत्यस्मात् शब्दात् तत्र ठगि सति पौर्वपदिकः औत्तरपदिकः उत्तरपदशब्दाच्च ठगि सति औत्तरपदिकः इत्यपि रूपं सम्भवति। सम्यक्। एवं खलु। तर्हि तत् पूर्वपद नाम पूर्वपदम् अधिकृत्य कृतः ग्रन्थः पूर्वपदम् इत्येव उपचारात् लक्षणया तद् गृह्णाति तस्य ग्रहणं करोति यः सः पौर्वपदिकः। एवम् उत्तरपदम् अधिकृत्य अथवा उत्तरपदं विषयीकृत्य लिखितः ग्रन्थः अथवा यः कोऽपि विषयविशेषः तद् गृह्णाति यः सः औत्तरपदिकः भवति इति अर्थः तत्र ग्राह्यः शब्दस्यास्य। सम्यक्। अपि च गतसूत्रे एकम् अवधानं कुर्वन्तु। आक्रन्दशब्दात् ठगपि भवति ठञ् अपि भवति। रूपे भेदः नास्ति परन्तु तत्र किमित्युच्यते चेत् ञित्करणात् स्वरे विशेषः भवति इति तु अस्ति। सम्यक्। अतः तत्र समानमेव रूपं भवति। अत्रत्यञ्च विवरणम् अस्माभिः कृतमेव। क्वथ्यं पदोत्तरं पदं गृह्णाति। तर्हि अद्यतनपाठे वयं तावत् एतावन्तमेव विचारम् अत्र विचारयन्तः स्मः। इतः अग्रे वयं सूत्रम्
अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्राग्वहतीयप्रकरणस्यास्य अथवा ठगधिकारप्रकरणस्यास्य अस्माकं क्रमे एषः 7मः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।